हरिः ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्वेषावहै। ॐ शान्ति शान्ति शान्तिः। हरि ओम तत्सत्। ॐ नमो भगवते वेदपुरुषाय नमः। ॐ नमः श्री गुरुचरणकमलेभ्यो नमः। ॐ नमः श्री भगवते रामकृष्णाय नमः। ॐ नमः श्री भगवत्यै मात्रे देव्यै नमः। ॐ नमः श्री भगवते यतिराजाय नमः। ॐ गणनाथ सरस्वती रविशुक्रबृहस्पति पञ्चैतान् संस्मरन्नित्यं वेदवाणीं प्रवर्तयेत्। अथ शुक्लयजुर्वेदीयं पुरुषसूक्तम्। अस्य सूक्तस्य साध्यनारायण ऋषिः अनुष्टुप् छन्दः। परब्रह्मपुरुषात्मको नारायणो देवता। श्रीरामकृष्णप्रीत्यर्थे ब्रह्मयज्ञजपे च विनियोगः। हरिः ॐ सहस्राशीरेखा पुरुखाः सहस्राक्षाः सहस्रपाद स भूमिगुं सर्वतः स्मृत्वात्यतिष्ठद्दशाङ्गुलं पुरुक एवेदगुं सर्वं यद्भूतं जज्जवाभ्यं भूतामृतत्वस्येषानो जदन्नेनातिरोहति। एतावानस्य महिमा तोज्यायांश पूरुकः पादोऽस्य विश्वाभूता नित्रिपादस्यामृतं देवे त्रिपादूर्ध्व उदयत्पुरुकः पादोऽस्येह भवत्पुनः ततो विक्वन् व्यक्रामत्साशना नशने अभि ततो विराडजायत विराजो अधिपूरुकः स जातो अत्यर्च्यत पश्चात् भूमिमतो पुरः तस्मादज्ञात् सर्वभूताः संवृतं प्रकदाज्यम् असोंसांशक्रे वायव्या नारण्या ग्राम्या सजे तस्मादज्ञात् सर्वभूताः सामानि जगिरे छन्दागुंसि जगिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त जे केचो भयादतः गावो हजगिरे तस्माज्जाता अजावयः तं जज्ञं वरेः क्षिप्रोक्षन् पुरुकं जातमग्रतः
तेन देवा अयजन्त साध्या रेकायश्च जे जत्पुरुखं व्यदधुः कथिताभ्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमूरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य जद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शेष्णोद्योः समवर्तत पद्भ्यां भूमिर्देशः श्रोत्रात् तथा लोकान् अकल्पयन् जत्पुरुखेण हविका देवा जज्ञमतन्वत वसन्तोऽस्यासीदाज्यङ्ग्रीग्म इद्मः शरद्भवेः सप्तास्यासन् परिधयस्त्रीः सप्त समिदः कृताः देवा यद्यगन्तन्वाणा अवदनन् पुरुकं पशुम् जज्ञेन जज्ञमयजन्त देवा स्थानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्त जत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संहृताः पृथिव्यैरसा च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्त्यस्य देवत्वमा जानमग्रे वेदाहमेतं पुरुकं महान्तमादिर्यवर्णन् तमसः परस्तात् तमे भविदित्वातिमित्तुमेति नान्यः अन्ता विद्यते यणाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधाभिजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् तस्वैवं ब्राह्मणो विद्यातस्य देवा असन्वशे श्रेष्ठते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यातं इष्णन्निकाणामुम एकाण सर्वलोकं एकाण हरिः ॐ अथ शुक्लयजुर्वेदीयं महामृत्युञ्जयसूक्तम् अस्य सूक्तस्य वसिष्ठऋषिः अनुष्टुप्छन्दः मृत्युञ्जयो देवता श्रीरामकृष्णप्रीत्यर्थे ब्रह्मयज्ञजपे च विनियोगः। हरिः ॐ वायगुं सोमव्रते तव मनस्तनु कुविव्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्वस्राम्बिकया तञ्जुकस्वस्वा ऐकते रुद्रभाग आकुस्ते पशुः अवरुद्रमदि मज्जवदेवन्
त्र्यम्बकं जथानो वस्य संस्कारद्यथानः श्रेयसंस्कारद्यथानो व्यवसाययात भेखजमसि भेखयङ्गवेश्वाय पुरुकाय भेखयम् सुखं मेघाय मेख्यै त्र्यम्बकै जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकै जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतत्ते रुद्रा वसन्ते न परो मूजवतोति अवतत धन्वापि नाकावसः कृत्तिवास अहिगुं सन्नः शिवोतिः त्र्यायुकं जमदग्नेः कश्यपस्य त्र्यायुकम् जद्देवे कुत्र्यायुकं तन्नो अस्तु त्र्यायुकम् शिवो नामासि स्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुगेर्नाद्याय प्रजननाय राय स्वोखाय सुप्रजास्वाय सुवीर्याय हरिः ॐ आप्यायन्तु ममाङ्गानि वाक् प्राणश्चक्षुश्रोत्रमतो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं मां ब्रह्म निराकुर्यां मा ब्रह्म निराकरो निराकरणमस्त्वनिराकरणं मेस्तु तदात्मनि निरतेय उपनिषत्सु धर्मा स्ते मयि सन्तो ॐ शान्ति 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 हरिः ॐ तत्सत् श्रीरामकृष्णार्पणमस्तु।